ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 10 श्लोका 8। धर्म आदिकान् धर्म आदिकान् धर्म आदिकान् धर्मादिकान् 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 अभिसृजन् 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 अथ कर्दमं च अथ कर्दमं च अथ कर्दमं च धर्मादिकान् अभिसृजन् धर्मादिकान् अभिसृजन् धर्मादिकान् अभिसृजन् अथ कर्दमं च अथ कर्दमं च अथ कर्दमं च धर्मादिकान् अभिसृजन् अथ कर्दमं च धर्मादिकान् अभिसृजन् अथ कर्दमं च धर्मादिकान् अभिसृजन् अथ कर्दमं च वाणीं विधाय वाणीं विधाय वाणीं विधाय विधिः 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 अङ्गज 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 विधिः अङ्गज विधिः अङ्गज विधिः अङ्गज विधिरङ्गज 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 संकुलः अभूत् संकुलः अभूत् संकुलः अभूत् संकुलोऽभूत् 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 वाणीं विधाय विधिरङ्गज वाणीं विधाय विधिरङ्गज वाणीं विधाय विधिरङ्गज संकुलोऽभूत् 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 वाणीं विधाय विधिरङ्गज संकुलोऽभूत् वाणीं विधाय विधिरङ्गज संकुलोऽभूत् वाणीं विधाय विधिरङ्गज संकुलोऽभूत् धर्मादिकान् अभिसृजन् अथ कर्दमं च वाणीं विधाय विधिरङ्गज संकुलोऽभूत् धर्मादिकान् अभिसृजन् अथ कर्दमं च वाणीं विधाय विधिरङ्गज संकुलोऽभूत् धर्मादिकान् अभिसृजन् अथ कर्दमं च वाणीं विधाय विधिरङ्गज संकुलोऽभूत् त्वत्बोधितैः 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 सनकदक्षमुखैः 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 तनूजैः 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 त्वत्बोधितैः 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 सनकदक्षमुखैः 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 त्वद्बोधितैः सनकदक्षमुखैः त्वद्बोधितैः सनकदक्षमुखैः त्वद्बोधितैः सनकदक्षमुखैः तनूजैः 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 त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितः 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 च च च उद्बोधितश्च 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 विरराम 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 तमः विमुञ्चन् तमः विमुञ्चन् तमः विमुञ्चन् तमो विमुञ्चन् तमो विमुञ्चन् तमो विमुञ्चन् उद्बोधितश्च विरराम उद्बोधितश्च विरराम उद्बोधितश्च विरराम तमो विमुञ्चन् तमो विमुञ्चन् तमो विमुञ्चन् उद्बोधितश्च विरराम तमो विमुञ्चन् उद्बोधितश्च विरराम तमो विमुञ्चन् उद्बोधितश्च विरराम तमो विमुञ्चन् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्चन् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्चन् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्चन्
धर्मादिकानभिसृजन् अथ कर्दमं च वाणीं विधाय विधिरङ्गजसङ्कुलोऽभूत् धर्मादिकानभिसृजन् अथ कर्दमं च वाणीं विधाय विधिरङ्गजसङ्कुलोऽभूत् धर्मादिकानभिसृजन् अथ कर्दमं च वाणीं विधाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्चन् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्चन् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्चन् धर्मादिकानभिसृजन् अथ कर्दमं च वाणीं विधाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्चन् धर्मादिकानभिसृजन् अथ कर्दमं च वाणीं विधाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्चन् धर्मादिकानभिसृजन्नथ कर्दमं च वाणीं विधाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः बोधितश्च विरराम तमो विमुञ्चन् धर्मादिकानभिसृजन्नथ कर्दमं च वाणीं विधाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्चन् धर्मादिकानभिसृजन्नथ कर्दमं च वाणीं विधाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्चन् धर्मादिकानभिसृजन्नथ कर्दमं च वाणीं विधाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्चन्